शान्तिन्ये नमः। स्नानीय ओम शान्त्यै शुद्धोदकरूपिण्ये नमः। शुद्धोदकञ्चाभाग्य एते गन्धादिलभ्यश्च उत्तरेण्य अद्य नासिकाग्रान्तरं विद्या ओम विरजानन्त्यै नमः। आगच्छेत्या भाग्या मूलमन्त्रेण सप्तवारम् अभिमन्त्र्य अर्घ्यादिपात्रेषु किञ्चित् किञ्चित् जलं निक्षिप्य शेषजलेन सर्वसन्धानादीन् आत्मानं च भूतेन प्रोक्षयेत्। ॐ तूं हूं घण्टायै नमः। ॐ यूं धूमोत्तिरायै नमः। तदूपं धूपपात्रं च भाग्या ॐ नं जगज्ज्योतिरूपाय नमः। दीपं दीपपात्रं च भाग्या गन्धादिभिरभ्यर्चयेत्। उद्धरिण्याम् अर्घ्यसलिलमादाय नासिकाग्रान्तमुद्धृत्य ॐ नमो भगवते सूत्रवती समेत श्री विश्वक्सेनाय नमः। आगच्छ आगच्छ आगच्छेत्या भाग्या आगतां तामभ्यर्च प्रणाम स्वागत प्रतिमा स्थापना अभिमुखीकरणमुद्रां प्रदर्श्य ॐ हृदयाय नमः। शिरसे स्वाहा शिखायै वषटो कवचाय हुं नेत्राभ्यां वषटो अस्त्राय वटो विश्वक्सेनमुद्रां प्रदर्श्य सपरिवाराय श्रीमते विश्वक्सेनाय नमः। हस्तयोः अर्घ्यं समर्पयामि। सपरिवाराय श्रीमते विश्वक्सेनाय नमः। पादयोः पाद्यं समर्पयामि। सपरिवाराय श्रीमते विश्वक्सेनाय नमः। आचमनीयं समर्पयामि। सपरिवाराय श्रीमते विश्वक्सेनाय नमः। स्नानानन्तरं शुद्धाचमनीयं समर्पयामि। सपरिवाराय श्रीमते विश्वक्सेनाय नमः। हस्ताभ्यलङ्करणाघां समर्पयामि। सपरिवाराय श्रीमते विश्वक्सेनाय नमः। ऊर्ध्वपुण्ड्रां धारयामि। सपरिवाराय श्रीमते विश्वक्सेनाय नमः। यज्ञोपवीतां समर्पयामि। सपरिवाराय श्रीमते विश्वक्सेनाय नमः। श्रीचन्दनं समर्पयामि। सपरिवाराय श्रीमते विश्वक्सेनाय नमः। श्रीमते विश्वक्सेनाय नमः। पुष्पैः पूजयामि। ॐ श्रीमते नमः। ॐ सूत्रवते नाथाय नमः। ॐ प्रसन्नवदनाय नमः। ॐ शान्ताय नमः। ॐ प्रभाकरसमप्रभाय नमः। ॐ वेत्रपाणये नमः। ॐ अनिकेशाय नमः। ॐ विश्वरक्षापरायणाय नमः। ॐ भक्तान्तराय विध्वंसिने नमः। ॐ अमात्याय नमः। ॐ शुभानिलये नमः। ॐ श्रीमते विश्वक्सेनाय नमः। नानाविधानमनस्वन्ततुलसी कुसुमानि समर्पयामि। सपरिवाराय श्रीमते विश्वक्सेनाय नमः। वैश्वानरहृदाय जातमन्यं कविगं सम्राजमनुजनानामासन्नापात्रं जनयन्त देवाः। श्रीमते विश्वक्सेनाय नमः। प्रत्यक्षदीपं दर्शयामि। धूपदीपानन्तरं युद्ध आचमनीयं समर्पयामि। यदा भागशः काश्मीरफलान् निवेदयामि। प्रोक्ष्य परिषिच्य शोषणदायै दुर्गा राममुद्रया निवेदयेदो। इदमिदं स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। हस्तो प्रक्षालयामि। आचमनीयं समर्पयामि। ताम्बूलं सुवर्णमन्त्रपुष्पदक्षिणां समर्पयामि। मङ्गलनीराजनं। विश्वक्सेन भगवान की। ओम तत्पुरुषाय विद्महे नेत्रहस्ताय धीमहि तन्नः शान्तः प्रचोदयात्। षोडशोपचार पूजा भगवान सर्वात्मा सर्वस्य सूत्रादि समेत विश्वक्सेनः सुप्रीतः सुप्रसन्नो वरदो भवतु। विश्वक्सेन प्रसादं प्रदत्तः भगवत्पादमूले विन्यसेत्। ॐ नमो नमो भवति जायमानो नाङ्गेकदृशमेत्यग्रे भागं देवेभ्यो विददात्यायत्पचन्द्रमास्तिरतिकामायो विश्वक्सेनमेधास्थानं प्रतिष्ठापयामि। ॐ यज्ञेन यज्ञमेनन्ददेवात्तावधर्माणि प्रलवान्यासन्न ते हनाकं महिमानप्रदन्ते तत्र पूर्वे साध्याः सन्ति देवाः सोमनाथे क्षेमाय पुनरातिष्ठति। शुद्ध्यर्थं वृद्ध्यर्थं शान्त्यर्थम्।